गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम् यो नित्यमच्युतपदाम्बुजयुग्मरुक्मं व्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो नतजनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्योस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तास्थ वेदान्तार्थः प्रकाश्यते। श्रीमद्वेदान्तदीपे द्वितीयस्य अध्यायस्य अविरोधाध्यायस्य द्वितीयः पादः तर्कपादः। स्मृतिपादानन्तरं तर्कपादश्चिन्त्यते। स्मृतिपादे स्मृतीनाञ्च सर्वेषां विचारविमर्शादिकं विधाय इदानीं तर्कपादे युक्त्यनुगुणत्वेन उपपादित पक्षानां च सर्वेषां परामर्शं करोति। तदादौ प्रथमम् अधिकरणं रचनानुपपत्त्यधिकरणं। रचनानुपपत्तेश्च नानुमानं प्रवृत्तेश्च पयोऽम्बुवच्चेत्तत्रापि व्यतिरेकानवस्थितेश्चानपेक्षत्वात् अन्यत्राभावाच्च न तृणादिवत् पुरुषाश्मवदिजेत्तथापि अङ्गित्वानुपपत्तेश्च अन्यथानुमितौ च ज्ञशक्तिवियोगात् अभ्युपगमेऽप्यर्थाभावात् विप्रतिषेधाच्च असमञ्जसम् इति नवसूत्रात्मकम् इदं प्रथमं रचनानुपपत्त्यधिकरणम्। अत्र पुनः सांख्योक्त प्रधानस्य जगत्कारणत्वं कथमपि न युज्यते इत्येव प्रतिपाद्यते। पूर्वतन पादे सांख्योक्त प्रधानस्य जगत्कारणत्वेन रूपेण श्रुतौ अभिधानं नास्ति इत्युपपादितम्। इदानीं युक्त्या आलोकयामः चेदपि प्रधानं जगत्कारणं भवितुं नार्हति इति तदुपपादयति। यतोहि प्रधानम् इत्येवं रूपेण भवति चेत् तत्प्रधानं सांख्यानां दृष्ट्या ईश्वर अनङ्गीकारात् ईश्वर अनधिष्ठितमेव प्रधानं भवति। नाम जगतीतले निखिलमपि वस्तु भगवदन्तर्यामिकमेव इत्येवं रूपेण साध्यते। स च परमपुरुषः अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी इत्याद्युक्तरीत्या सर्वं प्रविश्य तस्य नियमनादिकं करोति इति तु
सिद्धान्ते श्रुत्युक्तरीत्या वेदान्तिभिः अभ्युपगम्यते। परन्तु एते सांख्याः ब्रह्मतत्त्वस्यैव ईश्वरतत्त्वस्यैव अनङ्गीकारात् प्रधानम् इत्याकारकमपि जगत्कारणत्वेन रूपेण अङ्गीक्रियमाणं ब्रह्माधिष्ठितं तु न भवत्येव। अतः ब्रह्म अनधिष्ठितमेव प्रधानं तेषां मते। तत्तादृशं ब्रह्म अनधिष्ठितं प्रधानम् इत्याकारकं कथमपि युक्त्या अपि जगत्कारणं भवितुं नार्हति इति अस्मिन् अधिकरणे साध्यते। तदादौ रचनानुपपत्तिः, रचनानुपपत्तेः नानुमानं प्रवृत्तेश्च सांख्यतन्त्रसिद्धः प्रधानकार। तदादौ अस्य अधिकरणस्य पारायणं सांख्यतन्त्रसिद्धः प्रधानकारणवादः किं समीचीनयुक्तिमूलः उत न इति संशयः। समीचीनयुक्तिमूलः इति पूर्वः पक्षः घटाधिपत् विचित्रसन्निवेशजगत् कार्यं तद्वदेव स्वस्वरूपकारणविशेषारब्धं सुखदुःखमोहाद्यात्मकतया सत्त्वाद्यात्मकं जगत् सत्त्वरजस्तमोमूलकं तत्र महदादिपृथिव्यन्तानां घटाधिपत् परिणामित्वेन कारणापेक्षित्वा विशेषात् ते जगदुत्पत्तौ कारणकाष्ठा न भवन्ति। तेषां परिमितत्वेन अपरिमितजगदुत्पादन अशक्तेः अन्यूनानतिरिक्तानि साम्यावस्थानि अपरिमितानि सत्त्वरजस्तमांसि अव्यक्तप्रधानादिशब्दाभिधेयानि जगत्कारणं राद्धान्तस्तु रथप्रासादादिनिर्माणहेतुभूतदारुवादिवत् अचेतनं प्रधानं स्वस्वभावाद्यभिज्ञविचेतनानधिष्ठितं विचित्रजगद्रचनासमर्थमिति न केवलं प्रधानं कारणं। सूत्रार्थस्तु रचनानुपपत्तेश्च नानुमानम् अनुमीयत इति अनुमानं प्रधानं तस्य अचेतनस्य प्राज्ञा अनधिष्ठितस्य विचित्रसन्निवेश जगद्रचनानुपपत्तेः तन्न कारणम्। अचेतनस्य दार्वारेः प्राज्ञा अनधिष्ठितस्य रथप्रासादादिरचनानुपपत्तेर्दर्शनात् तदधिष्ठितस्य रचनाप्रवृत्तेर्दर्शनाच्च चकारात् सत्त्वादीनां द्रव्यगुणत्वेन शौक्ल्यादेरिव उपादानकारणत्वासम्भवं समुच्चिनोति। सत्त्वादयो हि कार्यगतलाघवप्रकाशादिहेतुभूताः कारणभूतपृथिव्यादिगताः तत्तत्स्वभावविशेषाः प्रवृत्तेश्च अनुपपत्तेः इति वर्तते। प्राज्ञानधिष्ठितस्य प्रधानस्य अपरिस्पन्दरूप प्रवृत्त्यनुपपत्तेश्च न प्रधानं कारणम्। पयोऽम्बुवच्चेत्तत्रापि पयसः अम्बुनश्च यथा प्राज्ञानधिष्ठितस्यैव दधिभावेन नारिकेलचूतादिविचित्ररसरूपेण च परिणामो दृश्यते तद्वत् प्रधानस्यापि केवलस्यैव जगदाकारेण परिणाम उपपद्यत इति चेत् परिहरति तत्रापीति तदपि पक्षीकृतम् इत्यर्थः। यत्र रथादिषु अचेतनस्य प्राज्ञाधिष्ठितत्वं दृष्टं तद्वत् तद्व्यतिरिक्तं हि सर्वं पक्षीकृतमेव। योऽप्सु तिष्ठन् इत्यादि श्रुतेः
तदपि प्राज्ञाधिष्ठितं व्यतिरेकानवस्थितेश्चानपेक्षत्वात् सर्गव्यतिरेकेण प्रतिसर्गावस्थया अनवस्थितप्रसंगाच्च केवलं प्रधानं न कारणम् अन्यानपेक्षत्वात् प्रधानस्य सर्वदैव हि सृष्टिः प्रसज्यते अन्यत्राभावाच्च न तृणादिवत् धेन्वादिना उपयुक्तं हि तृणात् तृणोदकादि स्वयमेव क्षीराकारेण परिणमते तद्वत् प्रधानमपीति न वक्तुं न शक्यते धेन्वादिना उपयुक्तस्यापि तृणादेः क्षीराकारेण परिणामः प्राज्ञाधिष्ठितत्वादेव भवतीति अभ्युपेतव्यं कुतः अन्यत्राभावात् अनडुहाद्युपयुक्तस्य प्रणहीनस्य वा तृणादेः क्षीराकारेण परिणामाभावात् पुरुषाश्मवदिति चेत् तथापि प्राज्ञानधिष्ठितमपि प्रधानं चैतन्यमात्रवपुः निष्क्रियः पुरुषः स्वसन्निधिमात्रेण सर्गादौ प्रवर्तयति यथा दृक्शक्तियुक्तः गमनशक्तिविकलः पङ्गुः पुरुषः अन्धं दृक्शक्तिविकलं प्रवृत्तिशक्तियुक्तं पुरुषं स्वसन्निधानात् प्रवर्तयति यथा च अयस्कान्ताश्मा स्वसन्निधानात् अयः प्रवर्तयति तद्वदिति चेत् परिहरति तथापीति तद्वदपि प्रधानस्य प्रवृत्तिः नोपपद्यते तत्र हि पङ्गोः पुरुषस्य गमनशक्तिविकलस्यापि मार्गोपदेशादिव्यापारः कदाचित्को दृश्यते अन्धस्य चाक्षुषव्यापारविरहेऽपि पङ्गूपदेशग्रहणादिः चेतनधर्मः अस्ति अयस्कान्तमणेरपि अयः प्रवृत्तौ कदाचित्कम् अयस्सन्निधानं विद्यते इह तु सन्निधिमात्रातिरेकितादृशः कश्चित् विशेषः उभयत्रापि न विद्यते पुरुषसन्निधानस्य नित्यत्वेन नित्यसर्गप्रसक्तिः तथा सति प्रतिसर्गाभावः अपवर्गाभावप्रसङ्गश्च अंगित्वानुपपत्तेश्च इतश्च गुणानाम् उत्कर्षापकर्षरूप अंगांगिभावेन जगत्प्रवृत्तिः प्रतिसर्गावस्थायां साम्यावस्थानाम् एकस्य उत्कर्षरूप अंगित्वानुपपत्तेश्च न संभवति तत्रापि उत्कर्षः अस्तीति चेत् सर्वदा सर्गप्रसङ्गः अन्यथानुमिदौ च न्यशक्तिवियोगात् उक्तप्रकारात् व्यतिरिक्तप्रकारेण प्रधानानुमितौ च प्रधानस्य ज्ञातृत्वशक्तिवियोगात् रचनानुपपत्त्यादयो दोषाः तदवस्थाः अभ्युपगमेऽप्यर्थाभावात् प्रधानानुमानाभ्युपगमेऽपि प्रधानेन प्रयोजनाभावात् न तदनुमेयम् पुरुषस्य भोगापवर्गार्थतया हि प्रधानप्रवृत्तेः सप्रयोजनत्वम् चैतन्यमात्रवपुषो निष्क्रियस्य नित्यनिर्विकारस्य पुरुषस्य इतरेतराध्यासकृत प्रकृतिदर्शनरूपभोगः तद्विवेचनरूप अपवर्गश्च न संभवति निर्विकारस्यैव प्रकृतिसन्निधानेन संभवति इति चेत् उभयोः नित्यत्वेन सर्वगतत्वेन च सन्निधानस्य नित्यत्वात् अपवर्गासिद्धिः तथाविधसन्निधेरेव अपवर्गहेतुत्वे भोगासिद्धिश्च विप्रतिषेधाच्चासमञ्जसम् विप्रतिषिद्धञ्च इदं सांख्यदर्शनं प्रकृतेः परार्थतया पुरुषो द्रष्टा भोक्ताधिष्ठाता इत्याहुः
प्रकृतेश्च पुरुषस्य भोगापवर्गार्थतया सप्रयोजनत्वञ्च प्रकृत्यैव साधनभूतया पुरुषः भोगम् अपवर्गञ्च अश्नुत इति च उक्तेः स च पुरुषः चैतन्यमात्रवपुः नित्यः निर्विकारः न द्रष्टा न भोक्ता न कर्ता इति च अत एव पुरुषो न बध्यते न च मोक्षसाधनम् अनुतिष्ठति न च मुच्यते इति वदन्ति। प्रकृतिः अचेतनभूतैव पुरुषसन्निधानात् पुरुषधर्मं चैतन्यं स्वस्मिन् स्वधर्मं कर्तृत्वं पुरुषे च अनुसन्धाय बध्यते मोक्षसाधनम् अनुतिष्ठति मुच्यते इति च आहुः। अध्यासरूपम् अनुसन्धानं हि चेतनधर्मः। तथा प्रकृतिः अनुपकारिणः पुरुषस्य भोगापवर्गस्वरूपं प्रयोजनं साधयतीति उपकारिणी इति च आहुः। अध्यासरूपबन्धादयः पुरुषस्य न सन्तीति इति चेत् कस्तस्य उपकारः एवमन्योन्यविरुद्धभाषणात् असमञ्जसम् इति रचनानुपपत्त्यधिकरणम्। प्रधानस्य कारणत्वमपि ब्रह्मान्तर्यामिकस्यैव ब्रह्मान्तर्यामिकत्वादेव सम्भवति। परमपुरुष अन्तर्यामित्वं नास्ति चेत् प्रधानमपि कारणमेव न भवति। प्रधानं तु कारणं, यथा परं ब्रह्म कारणं तथा न भवितुमर्हति। परं ब्रह्म तु स्वतन्त्रं कारणं, प्रधानं तु अचेतनं परब्रह्म अधिष्ठितमेव कारणं भवितुमर्हति। अतः सांख्योक्तं प्रधानं यद्वर्तते परब्रह्म अनधिष्ठितं तत् कथमपि कारणं भवितुं नार्हति। अतः तस्मिन् परब्रह्म अनधिष्ठिते अनधिष्ठितप्रकृतौ प्रधाने कारणत्व अयोगः कारणत्वं न युज्यते इति अस्मिन् अधिकरणे साध्यते। अतः एव संशयस्य प्रकारः इत्थं दर्शितः। सांख्यतत्त्वसिद्धः प्रधानकारणवादः नाम परब्रह्म अनन्तर्यामिक प्रधानं जगत्कारणम् इत्याकारकः वादः किं समीचीनयुक्तिमूलः उत न। अतः तर्कवादः, तर्केण एतत् साधयितुं शक्यते उत न, तर्केण एतत् साधयितुं शक्यते इति पूर्वपक्षः। न शक्यते, युक्तिमूलः अपि न भवति अयम् इति सिद्धान्तः। समीचीनयुक्तिमूलः इत्येवं रूपेण उच्यमानः पूर्वपक्षस्य अयमभिप्रायः तद्दर्शयति। समीचीनयुक्तिमूलः प्रधानकारणवादः कः? सांख्योक्त नाम सांख्यतन्त्रसिद्धप्रधानकारणवादः समीचीनयुक्तिमूलः इति पूर्वः पक्षः। कथं? पश्यन्तु, जगत् विचित्रसन्निवेशं, जगत् इत्याकारकं तु सृष्टं भवति, तत् चित्रविचित्ररूपेण तस्य सृष्टेः प्रकारः दृश्यते। विचित्रसन्निवेशः कथं चेत् घटादिकार्यवत् इत्यर्थः। घटोपि विचित्रसन्निवेशयुक्तः।
एकत्र कम्बु एकत्र ग्रीवा इत्येवं रूपेण तत् पृथुबुध्नोदरादिमान् इत्यादि रूपेण विचित्रसन्निवेशयुक्तः एव घटः भवति। एवं विचित्रसन्निवेशयुक्तः एव शरावः भवति। नाम घटस्य कृते योऽयं सन्निवेशो वर्तते बुध्नोदरादिमत्वं तदपेक्षया विचित्रसन्निवेशः भवति चेदेव शरावो भवति। तदपेक्षयापि विचित्रसन्निवेशो भवति चेदेव कुड्यं भवति। अतः एकैकस्य आकारस्य कृते अपि सृष्टस्य पदार्थस्य कृते अपि एकैकः सन्निवेशविशेषः भवति। यथा आसनं, मोबैल्, पत्रं, वस्त्रम् एकैकस्य एकैकरीत्या सन्निवेशः। अतः विचित्रसन्निवेशयुक्तः एव सन्निवेश इदं जगति इत्याकारकं विचित्रसन्निवेशं कथं घटादिवत् घटादिवत् विचित्रसन्निवेशयुक्तम् इदं यत् जगत् परिदृश्यमानं वर्तते तज्जगत् कार्यं। जगत्तु कार्यमेव, यथा घटः कार्यं तथा जगत् कार्यं। तद्वदेव स्वस्वरूपकारणविशेषारब्धम्। इदं कार्यं यद् वर्तते तत्कार्यमपि तदीयविचित्रसन्निवेशयुक्त यत् स्वरूपं भवति तत्कृते योग्यरूपेणैव कारणसमवायः भवति चेत् तत्तादृशं युक्तं भवति। नाम मृत्तिकाम् उपादाय घटनिर्माणार्थं कश्चन कार्यक्रमविशेषः, प्रक्रियाविशेषः, व्यापारविशेषः क्रियते चेत् घटः सिद्धो भवति। अन्यथा घटः सिद्धो न भवति। किञ्चित् मृद्लिङ्गवत् किमपि सिद्धं भवति। शरावः निर्मातव्यः चेत् तदर्थं विशेषकार्यारब्धत्वम् अपेक्षितम्। अतः तत् स्पष्टयन्ति अत्र स्वस्वरूपकारणविशेषारब्धम्। स्वकीयं जगतः यत् स्वरूपं सिद्धं वर्तते तत्कृते यत् कार्यविशेषादिकं कारणविशेषादिकम् अपेक्षितं तेन आरब्धं भवति चेदेव तत्तादृशं सिद्धं भवति। यथा घटः तदर्थं कारणविशेषारब्धत्वं भवति चेत् घटः सिद्धो भवति। तद्वत् जगत्सिद्ध्यर्थं तदर्थम् अपेक्षित कारणविशेषारब्धत्वं तत्र भवति चेदेव तत् जगत् इत्याकारकं कार्यं सिद्धं भवति। अतः पंचभूतानां सृष्टिः इत्यादि यस्य कस्यापि जगति विद्यमानस्य प्रत्येकस्यापि वृक्षादीनां, तरुगुल्मादीनां, पृथिव्यादीनां, वायुवादीनां यस्य कस्यापि सृष्टिर्भवतु तत्कृते कारणविशेष आरब्धत्वम् अपेक्षितम्। नाम स्वकीयस्वरूपं यद्वर्तते तत्कृते अपेक्षितप्रकारविशेषः अत्र आरब्धो भवति चेदेव तेनैव तत्कार्यं सिद्ध्यति। अतः तत् स्पष्टयन्ति स्वस्वरूपकारणविशेषारब्धं कार्यं। किं कार्यं? जगद्रूपं कार्यम्। तत्र लोके एतादृशवस्तूनां सम्बन्धेन सुखदुःखादिकं भवति। घटस्य सम्बन्धो भवति चेत् सुखं, जलानयनं सुकरं। घटस्य सम्बन्धो नाभवत्, शरावस्य अभवत्, तर्हि जलानयनं क्लेशकरं। शरावेण जलमानयनम् इति चेत् वारं वारम् आनयितव्यं, किञ्चिदेव जलमायाति, आगच्छति चेदपि महिः निष्पतति। घटः भवति चेत् तेन अधिकमपि जलमायाति, अपेक्षितरीत्या आयाति। एवञ्च आनयनवेलायामपि बहिः कुत्रापि न पतति, पूर्णरूपेण आनेतुमपि शक्नोति। आनीतञ्च तद् घटे संरक्षितुमपि अर्हति। शरावे संरक्षणमपि क्लेशाय कल्पते, धूलीकणादिकञ्च अधिकादधिकं पतति तत्र। अतः एवं रूपेण
तदीय पश्यन्तु सुखदुःखाद्यात्मकं तद्भवति एकं सुखं भवति एकं दुःखं भवति जगतीतले विद्यमानवस्तुप्रकारादिकं यद्वर्तते एकस्य सम्बन्धेन दुःखं भवति एकस्य प्राप्त्या सुखं भवति अपरस्य प्राप्त्या मोहः अपि भवति सुखदुःख मोहात्मकम् इदं जगत् तत् केन भवति सत्वगुण रजोगुण तमोगुणादि सम्बन्धेन भवति अतः प्रकृतिः प्रधानं सत्वरजस्तमोमयम् इत्येवं रूपेण उच्यते सत्वविशिष्टस्य वस्तुनः सम्बन्धेन सात्विकस्यैव वस्तुनः सिद्धिः भवति तेन सुखं भवति रजोभूयिष्टस्य वस्तुनः रजोभूयिष्टस्य कारणवस्तुनः सम्बन्धेन कार्यवस्तु अपि राजसं जायते तेन दुःखं भवति अथवा मोहः भवति यदि तमोभूयिष्ट कारणवस्तु तेन वस्तु कार्यं जायते तर्हि तद्वस्तु तामसं वस्तु पूर्णरूपेण तमोगुणविशिष्टम् अतः दुःखाय भवति अतः रजोरागात्मकं जगत् इदं जगत् कीदृशं भवति इति चेत् सुखात्मकं भवति दुःखात्मकं भवति एवञ्च मोहात्मकं च भवति अतः तत् स्पष्टयन्ति अत्र सुखदुःखमोहाद्यात्मकतया सत्त्वाद्यात्मकं जगत् अतः इदं जगद्यद्वर्तते कार्यस्य जगतः दर्शनेन कारणं यत् प्रधानं वर्तते मूलं वर्तते तत्रापि सत्त्वरजस्तमोमयत्वं वर्तते इति ज्ञायते सत्त्वभूयिष्ठता सत्त्वं रजः तमः एतत्त्रयं समानरूपेण भवति चेत् सृष्टिरेव न भवति एकस्य आधिक्यं भवति चेत् तदानीं सात्विकं द्वितीयस्य आधिक्यं भवति चेत् राजसं तृतीयस्य आधिक्यं भवति चेत् तामसं भवति वस्तु सृष्टं भवति तामसवस्तुसम्बन्धेन पुरुषः दुःखी भवति राजसवस्तुसम्बन्धेन मोहितो भवति सात्विकवस्तुसम्बन्धेन एषः पुरुषः सुखी भवति एतादृशमेव जगत् अस्ति तत्तादृशमेव भवति अतः सुखदुःखमोहाद्यात्मकतया इदं जगत् सत्त्वाद्यात्मकम् सत्त्वरजस्तमो रूपगुणात्मकं जगत् अतः सत्त्वरजस्तमो रूपगुणात्मकत्वात् कार्यस्य मूले अपि सत्त्वरजस्तमोमयत्वं स्यादेव मूलं किं प्रधानम् अतः तद्मूलमेव तत् अतः सत्त्वरजस्तमो मूलकम् सुखदुःखमोहाद्यात्मकतया सत्त्वाद्यात्मकम् इदं जगत् सत्त्वरजस्तमो रूपात्मकम् इदं जगत् सत्त्वरजस्तमो मूलकम् इति स्पष्टरूपेण ज्ञायते अतः यद् स्वस्वरूपकारणविशेषारब्धम् इति यत् पूर्वमुक्तं स्वकीयं यत् स्वरूपं वर्तते तत्कृते यत् कारणं वर्तते मूलं वर्तते तेन प्रकारेण तत् केन प्रकारेण आरब्धं भवति तदनुगुणत्वेन रूपेण कार्यं भवति जगद्भवति एवञ्च जगद् यथा दृश्यते तदाधारेण वयं तन्मूलमपि एतत् प्रकारमेव भवेदित्येवं रूपेणापि वयं निश्चेतुं शक्नुमः जगतः सत्त्वरजस्तमो मूलत्वात् सत्त्वरजस्तमोमयत्वात् सुखदुःखमोहात्मकत्वात् तन्मूले प्रधाने कारणे सत्त्वरजस्तमोमयत्वं वर्तते इत्येवं रूपेण निश्चीयते तदाधारेणैव सत्त्वरजस्तमो मूलकम् इति विद्यमानत्वात् सत्त्वरजस्तमो विशिष्टं किं तत् इति चेत् प्रधानमेव अतः प्रधानमेव कारणमिति खलु स्वीकर्तव्यम् तत्र
महदादि पृथिव्यन्तानां सृष्टौ प्रकृतेर्महान् महतः अव्यक्तम् अव्यक्तात् पुरुषः एवं रूपेण खलु उच्यते। अव्यक्तात् अव्यक्तात् पंचेन्द्रियाणि पंचभूतानि पंचतन्मात्राणि इत्येवं रूपेण खलु उच्यते पुरुषः न। एवं अचेतनस्य सृष्टिक्रमः तत्र उपपाद्यते। अन्ततो गत्वा तत्र इन्द्रियादीनां रजोगुणविशिष्ट इंद्रियादीनां रजोगुण राजस रजोगुण संबंधेन इंद्रियादिकं सात्विकं जायते। एवञ्च तमोगुण संबंधेन पृथिव्यादिकं जायते। तत्रापि पृथिव्यादिकं तन्मात्रमूलकम् इत्येवं रूपेण उच्यते। तदानीम् आकाशत्वं शब्दतन्मात्रात् आकाशात् स्पर्शतन्मात्रद्वारा वायुः इत्यादि रूपेण पृथिवीपर्यन्ता सृष्टिः अपि तत्र उच्यते। अतः स्पष्टयति यत् महदादि पृथिव्यन्तानां घटादिवत् परिणामित्वेन यथा घटः मृदा जायते तदानीं मृत्परिणामः एव घटः, तथा प्रधानस्य परिणामः एव खलु एतत् सर्वमपि। प्रकृतेर्महान् महतः अव्यक्तम् अव्यक्तात् पंचतन्मात्राणि पंचज्ञानेन्द्रियाणि पंचभूतानि इत्येवं रूपेणैव खलु उच्यते। तदानीं सृष्टिक्रमः अपि सृष्टौ अपि पूर्वं यदासीत् तस्यैव परिणामः खलु। कथं परिणामः चेत् यथा घटः मृदः परिणामः तथा प्रधानस्य परिणामः एव पृथिवी, प्रधानस्य परिणामः एव पंचभूतानि, प्रधानस्य तस्य प्रकृतेः परिणामः एव पंचेन्द्रियाणि पंचज्ञानेन्द्रियाणि पंचकर्मेन्द्रियाणि। एवमेव खलु उच्यते। प्रकृतेर्महात् महान् महतः अहङ्कारः, तत्र अहङ्कारः अपि सात्विकाहङ्कारः राजसाहङ्कारः तामसाहङ्कारः इत्येवं रूपेण उच्यते। तदानीं राजसाहङ्कार सहकृतात् तामसाहङ्कारात् पंचभूतानि जायन्ते, राजसाहङ्कार सहकृतात् सात्विकाहङ्कारात् पंचेन्द्रियाणि मनः इत्यादीनि जायन्ते इत्येवं रूपेण उच्यते। यतोहि तत्र इन्द्रियाणि वर्तन्ते खलु, इन्द्रियादिषु प्रकाशः अस्ति। स च प्रकाशः सत्त्वगुणस्य गुणः, सात्विक सत्त्वगुणस्य प्रभावः कार्यम्। अतः इन्द्रियादीनि सर्वाण्यपि तस्मात् जायन्ते इत्येवं रूपेण उच्यते। तत्र राजसाहङ्कारः मध्ये तिष्ठति, केवलं तस्य सहयोगः एव, एतत् सहकृतात् सात्विकाहङ्कारात्, एवञ्च एतत् सहकृतात् राजसाहङ्कारसहकृतात् तामसाहङ्कारात् इत्यादि रूपेण तत्र उच्यते खलु। अतः प्रकृतेः पृथिवीपर्यन्तसृष्टिः तदेव वदन्ति, पश्यन्तु। महदादि पृथिव्यन्तानां घटादिवत् परिणामित्वेन यथा घटादीनां परिणामः भवति, मृत्तिकायाः परिणामः इति, तद्वत् इत्यर्थः। एवं तन्तोः परिणामः खलु पटः, एवं रूपेण कारणापेक्षित्व अविशेषात्, कारणापेक्षा नास्ति चेत् तत्तु कथमपि न भवति। कारणं मृत्, अतः एव घटः जायते, अन्यथा तन्तुभ्यः अपि घटः जायेत एवं तु न भवति। कारणविशेषः यादृशः तत्तादृशः एव कार्यविशेषो जायते। अतः जगदुत्पत्तौ अपि यद् कारणापेक्षित्व अविशेषात् ते जगदुत्पत्तौ कारणकाष्ठा न भवन्ति। तेषां परिणामित्वेन अपरिमित जगदुत्पादन अशक्तेः ते
जगदुत्पत्तौ कारणकाष्ठा न भवन्ति जगद्रूप प्रपञ्चस्य सृष्टौ ते कारणरूपेण ते न भवन्ति किमर्थं न भवन्ति इति चेत् तेषां परिणामः एव खलु जगत् सत्वरजस्तमो रूपाणां गुणानां परिणामः एव जगत् जगदित्याकारकं तु परिमितं नास्ति अपरिमितम् अपरिमितस्य एतादृशस्य एतस्य जगतः उत्पत्तौ अपरिमित जगदुत्पादन अशक्तेः अन्यून अनतिरिक्तानि अतः अपरिमित जगदुत्पत्तौ एतेषां कारणत्वं न भवति कथं कारणत्वं वक्तव्यं तर्हि इति चेत् अन्यून अनतिरिक्तानि साम्यावस्थानि अपरिमितानि सत्वरजस्तमांसि अव्यक्तप्रधानादि शब्दाभिधेयानि जगत्कारणम् अतः अस्य एतादृशस्य चित्रविचित्ररूपेण विद्यमानस्य प्रपञ्चस्य सृष्टौ केवलं प्रधानं कारणं न भवति प्रधानगताः इमे गुणाः वर्तन्ते खलु सत्वं रजः तमः ते गुणाः तेषां गुणानाम् आधारेणैव एतादृशः सृष्टिः भवति साम्यावस्थायां न भवति विषम अवस्थायां भवति नाम प्रकृतौ प्रधाने ये गुणाः वर्तन्ते तेषां गुणानां यथा विषमता तथा सृष्टिः भवति विषमे आधिक्यं सत्त्वस्य भवति चेत् तदानीं सात्विकाः जायन्ते तमसः आधिक्यं चेत् तामसानि वस्तूनि प्रपञ्चे दुःखमूलानि जायन्ते राक्षसादीनां सृष्टिः अपि तदाधारेणैव भवति एवमेव खलु तस्य आधारेणैव एतादृशस्य चित्रविचित्रस्य प्रपञ्चस्य सृष्टिर्भवति इति वक्तुं शक्यते अन्यथा प्रधानस्य कारणत्वं कथं वक्तुं शक्यते केवलं प्रधानं तु एवं कारणं न भवति एतत् प्रधानं सत्वरजस्तमोमयमेव प्रधानमतः प्रकृतिः नाम का इति चेत् सत्वरजस्तमोमयी प्रकृतिः इत्येव उच्यते सत्वरजस्तमोमयी प्रकृतिः तस्मिन् तत्तादृशस्य सामर्थ्यस्य विद्यमानत्वादेव हेतोः समर्थस्य एतादृशस्य चित्रविचित्ररूपेण विद्यमानस्य प्रपञ्चस्य सृष्टिर्भवति वयं लोकेपि व्यवहरामः खलु अयं सात्विको ग्रामः अयं राजसो ग्रामः एषः मार्गः उत्तमः नास्ति एष तु मार्गः मध्यमः एतस्मिन् समाजे विद्यमानेषु जनेषु अस्माभिः जागृतैर्भाव्यं कुतः तत्र ते दुष्टाः एव अधिकाः नाम संहारशीलस्वभावाः नाम तमोमयस्वरूपाः इत्यर्थः एवम् एकस्मिन् प्रान्ते तु सात्विकाः एव भवन्ति तत्र कोऽपि क्लेशो नास्ति यथा भारतं देशः तत्र दुःखमेव न भवति यत्र क्वापि यथागतमपि भवितुमर्हति स्वातन्त्र्यमपि भवति एवञ्च तावदधिकरूपेण कुत्रापि एतेषां कृते दुःखम् इत्याकारकं न भवति यतोहि तत्र सत्त्वगुणस्यैव आधिक्यं वर्तते इति सात्विकप्रदेशे सात्विकानामेव जनिः भवति नाम सात्विकः प्रान्तः एव सः नाम सत्त्वगुणभूयिष्ठः एव सः एवं पदार्थेष्वपि सात्विकः पदार्थः राजसः पदार्थः तामसः पदार्थः इति तदीयकार्यं यद्वर्तते तदाधारेण वयम् अनुमातुमपि शक्नुमः ज्ञातुमपि शक्नुमः अतः युक्त्या अपि प्रपञ्चम् आलोक्य वयं निश्चेतुं शक्नुमः यत् एतादृशं सत्वरजस्तमोमयं प्रधानं जगतः कारणम् इति युक्त्यापि उपपादयितुं शक्यते
अतः स्पष्टयन्ति समीचीन युक्तिमूलः अयं प्रधानकारणवादः। यत् अपरिमितानि सर्वाण्यपि सत्त्वरजस्तमांसि अव्यक्तप्रधानशब्दाभिधेयानि, एतेषां सर्वेषां तु एकैकं शब्दादिकमपि भवति खलु, पदादिकमपि। किमिति? प्रकृतेर्महान् महतः अव्यक्तम्, अव्यक्तात् अहङ्कारः, अहङ्कारात् एतेषां पञ्चभूतानां अन्येषां पञ्चेन्द्रियाणाम् इन्द्रियाणां च सृष्टिः, एकादश इन्द्रियाणां सृष्टिः इत्यादिरूपेणापि उच्यते खलु। तस्य कृते पृथक् पृथक् नाम अभिधानम् इत्यादिकं सर्वमपि भवति। अतः स्पष्टयन्ति अव्यक्तप्रधानादि शब्द अभिधेयानि। अतः एतादृशस्य सत्त्वरजस्तमो भूयिष्ठस्य विचित्रस्य प्रपञ्चस्य कारणमपि यत् प्रधानं वर्तते, यत् अव्यक्तं वर्तते, तत् एतादृशविचित्रसामर्थ्ययुक्तं। किमर्थमिति चेत् सत्त्वरजस्तमो भूयिष्ठं। केवलं कथम् उच्यते इति चेत् सत्त्वरजस्तमो भूयिष्ठानां च विशिष्टानां सृष्टिमालोक्य एतत् वयं निर्धारणं कर्तुं शक्नुमः। अतः अयं प्रधानकारणवादः साङ्ख्योक्तः। कीदृशः? साङ्ख्यतन्त्रसिद्धः प्रधानकारणवादः, ब्रह्म अनन्तर्यामिकः प्रधानकारणवादः, नाम ब्रह्म अनधिष्ठितप्रधानकारणवादः समीचीनयुक्तिमूलः इति खलु सिद्ध्यति। इत्येवं रूपेण प्रबले पूर्वपक्षे प्राप्ते उच्यते राद्धान्तस्तु रचनानुपपत्तेः प्रवृत्तेश्च नानुमानम् अनुमानं न कारणम् इत्यर्थः। कथं दर्शयति? रथप्रासादादिनिर्माणहेतुभूत दार्वादिवत् अचेतनं प्रधानं स्वस्वभावाद्यभिज्ञचेतन अनधिष्ठितं विचित्रजगद्रचनासमर्थं न केवलं प्रधानं कारणम्। केवलं सत्त्वरजस्तमो भूयिष्ठं प्रधानं भवति चेत् तेन कार्यं न जायते। कार्यस्य उपजनिः उत्पत्तिः कारणे एकः अधिष्ठाता भवति चेदेव भवति। लोकेपि पश्यन्तु, रथः निर्मितो भवति, तदानीमेव सः रथः यदा च तं रथं चालयितुं शक्यते, चालयन् एकस्मात् अपरं देशम् अधिगन्तुमपि शक्नोति, तदानीमेव तत् भवनं। यदा च एकः उत्तमः तान्त्रिकः इंजिनियर् तस्य अध्यक्षरूपेण भूत्वा निर्माणं करोति, अन्यथा तस्य भवनस्य भव्यत्वमेव अपगच्छति। तद् भव्यं भवनमेव न भवति, भवनमेव न भवति कदाचित्, नाममात्रं भवनम् इत्यादि रूपेणापि भवति, किमपि कार्याय अपि न कल्पते। एकः चेतनः अधिष्ठितः न भवति चेत् कथं भवनं निर्मितं भवितुमर्हति? एकः चेतनः अनधिष्ठितः चेत् रथस्य निर्माणं वा कथं, निर्मितस्य रथस्य सञ्चारणादिकं वा कथं? यथा कदापि चेतन अनधिष्ठितः रथः कार्याय न कल्पते, यथा चेतन अनधिष्ठितं भवनं
ಭವ್ಯಂ ಭವನಂ ಯೋಗ್ಯಂ ಭವನಂ ಯೋಗ್ಯಂ ಭವನಂ ನಿವಾಸಯೋಗ್ಯಂ ಭವನಂ ಇತ್ಯೇವಂ ರೂಪೇಣಾಪಿ ನ ಸಿದ್ಧ್ಯತಿ ತದ್ವತ್ ಚೇತನಾನಧಿಷ್ಠಿತಂ ಪ್ರಧಾನಂ ಕಾರ್ಯಂ ನ ಜನಯತಿ ಯದ್ಯಪಿ ಸತ್ವರಜಸ್ತಮೋ ಭೂಯಿಷ್ಠಂ ತಾದೃಶ ಸತ್ವರಜಸ್ತಮೋ ರೂಪ ಗುಣೇನೈವ ಜಗತ್ ನಿರ್ಮಿತಂ ನ ಭವತಿ ಸತ್ವರಜಸ್ತಮೋ ಭೂಯಿಷ್ಠಂ ಪ್ರಧಾನಂ ಚೇತನ ಅಧಿಷ್ಠಿತಂ ಭವತಿ ಚೇದೇವ ನಿರ್ಮಿತಂ ಭವತಿ ಕಾಷ್ಠವಿಶೇಷಃ ಅತ್ರ ವರ್ತತೆ ತಕ್ಷಕಃ एव नास्ति तर्हि आसनादिकं सिद्धं भवति वा सृक्सृवादिकं निर्मितं भवति वा यज्ञाद्याचरणार्थं दर्व्यादिकं निर्मितं भवति वा व्यञ्जनादि परिवेशनार्थं चेतन अधिष्ठितं भवति चेदेव सः लोहखण्डः दर्वीरूपेण आकारं भजते चेतन अनधिष्ठितं तु वस्त्रमपि कुविन्देन निर्मितं न भवति कुविन्दरूपः चेतनः अधिष्ठितः कुलालरूपः चेतनः अधिष्ठितः अतः घटः निर्मितो भवति अतः स्पष्टयति पश्यन्तु रथप्रासादादिनिर्माणहेतुभूत दार्वादिवत् दारु नाम काष्ठः दार्वादिवत् अचेतनं प्रधानं स्वस्वभावाद्यभिज्ञचेतन अनधिष्ठितं दारोः कोऽयं स्वभावः इत्यादिकं यः जानाति तत्तादृशः एव तक्षकः तस्मात् दारुभवनं निर्मातुं शक्नोति काष्ठभवनं निर्मातुम् अर्हति तदीयं स्वभावादिकमपि न जानाति चेत् कथं कर्तुं शक्नोति लोहस्य स्वभावं जानाति प्रकारादिकं जानाति स्वरूपादिकं जानाति अतः लोहकारः लोहेन पात्रादिकं निर्माति अन्यथा तु तस्मात् निर्मितमेव न भवति तत् अतः स्पष्टयन्ति स्वस्वभावाद्यभिज्ञ चेतन अनधिष्ठितं तदीय स्वभावादि अभिज्ञचेतनेन अधिष्ठितं न भवति चेत् अध्यक्षितं न भवति चेत् तदानीं विचित्रजगद्रचना असमर्थमिति न केवलं प्रधानं कारणम् अतः एतादृशस्य चित्रविचित्ररूपेण विद्यमानस्य प्रपञ्चस्य निर्माणं मिथ्याकारकं चेतनानधिष्ठितं कथमपि भवितुं नार्हति अतः रचना एतादृशी रचना जगतः या वर्तते सा न उपपद्यते चेतनानधिष्ठितं भवति चेत् नोपपद्यते इंजिनियर् अभियन्ता तदनधिष्ठितं भवति चेत् भवन निर्माणादिकं न भवति केनाल् इत्यादीनां निर्माणमपि न भवति तेन कृषिकार्यमपि योग्यरूपेण न भवति पातुं जलादिकमपि प्रवाहितं योग्यं तत्तद् ग्रामीणैः अवाप्तुमपि न शक्यते अभियन्तुः सहयोगः नास्ति चेत् अधिष्ठानं नास्ति चेत् इत्यर्थः इसलिए ही अतएव तो लोके उच्यते उत्तमः इंजीनियर् कदाचित् न स्यात् अतः कार्यम् एवम् अभूत् इत्येवं रूपेण अतः चेतनाधिष्ठितत्वं तु सम्भवेदेव एतादृशविचित्र प्रपञ्चस्य अभियन्ता तु अहं न भवितुमर्हामि भवान् न भवितुमर्हति सोऽपि न भवितुमर्हति राजाधिराजा चक्रवर्ती सम्राडपि न भवितुमर्हति तर्हि अन्यः कश्चन चेतनः स्यादेव स च चेतनः महाचेतनः परमपुरुषः परमात्मा सः श्रीमन्नारायणः सः एव अघटितघटनासमर्थः एतादृशं चित्रविचित्ररूपेण विद्यमानं प्रपञ्चं द्रष्टुमर्हति अतः चेतन अनधिष्ठितं किमपि वस्तुतत्त्वं नास्ति जगतीतले सर्वमपि परमपुरुष अधिष्ठितमेव इत्यर्थः अतः तदीयाम् आज्ञां प्रवृत्तिम् अन्तर्यामित्वं विना तृणमपि न चलति लोके इत्युच्यते
सूत्रार्थस्तु रचनानुपपत्तेश्च नानुमानम् अनुमीयते इति अनुमानं प्रधानं न कुतः रचनानुपपत्तेः एतादृशविचित्ररचना चेतना अनधिष्ठितं चेत् न भवति अतः अनधिष्ठितस्य रचना अप्रवृत्तेर्दर्शनात् यदि चेतना अनधिष्ठितं भवति चेतनाधिष्ठितं न भवति तर्हि जगत्सृष्टौ प्रवृत्तिरपि न भवति सत्यं खलु चेतना अनधिष्ठितं भवति चेत् मृदा घटः निर्मितो भवति वा न भवति तन्तुना कुविन्दप्रवृत्तिः न भवति चेत् कथमपि वस्तुस्य निर्माणं न भवति कथमपि न भवति अतः रचना प्रवृत्तेः दर्शनाच्च प्रवृत्तेः दर्शनाच्च अनुमानं प्रवृत्ते अनुमानं प्रवृत्तेश्च इत्यस्ति खलु अतः वदति रचना अप्रवृत्तेः चेतना अनधिष्ठितं भवति चेत् रचनायाः प्रवृत्तिरपि न भवति तत् कथं ज्ञायते दर्शनाच्च तत् स्पष्टरूपेण ज्ञायते खलु चकारात् सत्त्वादीनां द्रव्यगुणत्वेन शौक्ल्यादेरिव उपादानकारणत्व असंभवं समुच्चिनोति रचनानुपपत्तेर्दर्शनाच्च कुत्र अस्ति नानुमानं प्रवृत्तेश्च इति चकारः अस्ति खलु नानुमानं प्रवृत्तेश्च प्रवृत्तिरपि न भवति इति उक्तम् एवञ्च चकारात् किमुच्यते इति चेत् किं वदन्ति भवन्तः प्रकृतिः प्रधानं तद्गतसत्त्वरजस्तमोरूपगुणः अस्ति खलु तदाधारेणैव सृष्टिः भवति इति वदन्ति सत्त्वं रजः तमः कथं चेतनः वा सः न चेतनः सः गुणः गौणः सः गुणः कुत्रापि गौणरूपेण विद्यमानः कदापि चेतनस्य कार्यं कर्तुं नार्हति सः चेतनः न गुणः सः अतः वदन्ति गुणस्य सत्त्वादिकं गुणमेव खलु शौक्ल्यादिवत् शुक्लं शुक्लरूपं कृष्णः अस्ति खलु शौक्ल्यादिकं तत्तादृशरूपवत् एतदपि एकः गुणः अतः एते गुणाः उपादानकारणरूपेण न भवितुमर्हन्ति गुणानाम् उपादानत्वं कथं भवितुमर्हति कथमपि न गुणः कदापि समवायिकारणं न भवति नैयायिकाः अपि गुणानाम् असमवायिकारणत्वमेव वदन्ति उपादानकारणत्वं तु कथमपि न भवितुमर्हति गुणानां कृते अतः गुणस्य आधारेण सृष्टिर्भवति इत्यपि वक्तुं न शक्यते गुणः सहकारिकारणं भवितुमर्हति कदाचित् असमवायिकारणवत् परन्तु उपादानकारणं तु कथमपि न भवति अतः चकारेण तदपि उक्तं तत्र प्रवृत्तेश्च इति उपादानकारणत्व असम्भवं चकारेण समुच्चिनोति तस्य चकारेण समुच्चयः तदपि एकम् इत्येवं रूपेण उपादाय उक्तः सत्त्वादयो हि कार्यगत लाघवप्रकाशादिहेतुभूता सत्त्वादिगुणानां कार्यं किं भवति तस्मात् इति चेत् सत्त्वः चेत् लघुः भवति रजः चेत् मध्यमः भवति तमः चेत् अत्यन्तं भाररूपः भवति एवमेव खलु उच्यते लोकेपि एवमेव सात्विकः समाहितुं शक्यः समाधानादि कथमपि सः सात्विकः भोः अहमेव वदामि सः सङ्गीकरोति इति वदन्ति राजसः चेत् किञ्चित् अधिकः प्रयत्नः अपेक्षितः अन्यान्यमार्गादिकम् अनुसरणीयं भवति तामसः चेत् कथमपि समाधानं कर्तुमेव न शक्यते सः समाहितः एव न भवति कुतः तमः गुणः तत्र यद् कार्यगतलाघवप्रकाशादिहेतुभूताः लघुता भवति सत्त्वपदार्थे सत्त्वगुणे प्रकाशः भवति सत्त्वगुणे यथा इन्द्रियादिकं सात्विकं भवति कुतः तत्र प्रकाशाः एव जाज्ञे दृश्यन्ते एतत् सर्वं भारवहादिरूपेण विद्यमानं भवति अचेतनादिकम् एतत् सर्वमपि तामसमेव भवति अत्र कदापि
प्रकाशः तद् न दृश्यते, अन्यप्रकाशेनैव एते प्रकाशन्ते। अतः कार्यगतलाघवप्रकाशादिहेतुभूताः इमे गुणाः सत्त्वरजस्तमोरूपाः गुणाः कारणभूतपृथिव्यादिगताः तत्तत्स्वभावविशेषाः। कारणभूतपृथिव्यादिषु एते वर्तन्ते एते गुणाः इति गुणानां तेषां वृत्तिः एव उच्यते। सत्त्वरजस्तमोरूपेण विद्यमानानां तेषाम् आधारेण सृष्टिः ते एव सर्जनकारणत्वेन रूपेण भवन्ति इत्यादिकं तु सर्वथा न शक्यं। तथापि उपादानकारणं तु कथमपि न भवितुमर्हन्ति। प्रवृत्तेश्च अनुपपत्तेः इति वर्तते, नाम तस्य प्रवृत्तिरपि न सम्भवति तादृशस्य इत्यर्थः। चेतन अनधिष्ठितस्य प्राज्ञा अनधिष्ठितस्य प्रधानस्य पश्यन्तु, प्राज्ञा अनधिष्ठितं भवति चेत् तत् प्रधानं मिथ्याकारकं यद्वर्तते तत् विचित्रजगद्रचनानुगुण अनुगुणाद्यपरिस्पन्दरूप प्रवृत्त्यनुपपत्तेश्च। चेतन अनधिष्ठितं भवति चेत् सत्वं रजः तमः भवति चेदपि कारणे तस्य किमस्ति विषमता भवति चेदपि, नाम सत्वरूपस्य गुणस्य आधिक्यं तमोरूपस्य गुणस्य न्यूनता अस्ति प्रधाने, परन्तु चेतनसम्बन्धः नास्ति चेत् तस्मात् सृष्टिः न भवति। वदामः अपि इतना अच्छा पदार्थ है, नाम एतादृशम् अत्यन्तं योग्यं सात्विकं वस्तु एवमेव पतितं वर्तते आबहोः कालात्। कुतः? यद्यपि सः पदार्थः सात्विकः पदार्थः सत्त्वगुणभूयिष्ठः, परन्तु सात्विकानां पदार्थानां कार्यरूपेण उपजनिः नाभूत् यावत्पर्यन्तं चेतनस्य सम्बन्धः तत्र नाभूत्। रा मेटीरियल् रूपेणैव तद्भवति, परन्तु तस्मात् किमपि सृष्टिर्न भवति यावत्पर्यन्तं चेतनस्य अधिष्ठानं प्राज्ञाधिष्ठितत्वं न भवति। प्राज्ञाधिष्ठितत्वं भवति चेत् तस्मात् कार्यस्य आरम्भो भवति, सः स्रष्टुं प्रभवति इत्यर्थः। उत्तमः पाषाणविशेषो वर्तते। योग्यः स्थपतिः तत्सम्बन्धे नायाति तावत्पर्यन्तं तेन पाषाणेन मूर्त्यादीनां च उत्तमानां सात्विकानां सृष्ट्यादिकमपि न भवति। चेतनाधिष्ठितमेव तत् साधयितुं शक्नोति। यद्यपि सात्विकः पदार्थः सत्त्वगुणभूयिष्ठः सः, तथापि तेन उपजनिर्न भवति। प्रधानस्य विचित्र जगद्रचनानुगुण परिस्पन्दरूप प्रवृत्तिः अपि, तस्मात् विचित्र सृष्टिर्भवेत् खलु, तदर्थं तत्र परिस्पन्दोऽपि न भवति, प्रवृत्तिरपि न भवति। परिस्पन्दार्थं प्रवृत्तिर्भवेत् खलु, तदपि न भवति। कुतः? प्राज्ञानधिष्ठितम्। लोके बहूनि सात्विकानि अत्यन्तं पुरातनानि मन्दिराणि वर्तन्ते, तत्सर्वम् एवमेव वर्तते। कियत्पर्यन्तम् एवं भवति चेत् यावत्पर्यन्तं प्राज्ञा अधिष्ठितं न भवति तावत्पर्यन्तं। गाड़ी पड़े। अतः विचित्र जगद्रचनानुगुण परिस्पंद रूप प्रवृत्त्यनुपपत्तिः अपि तस्मिन् भवति। प्रवृत्तिरपि न अप्रवृत्तेः अपि उक्तं, प्रवृत्त्यनुपपत्तिः अपि वर्तते इति तदपि दर्शितम्। अनुपपत्तिः एका, अनन्तरम् अप्रवृत्तिः एका, इदानीं प्रवृत्त्यनुपपत्तिः अपि एका। चकारेण तदपि दर्शितं,
समुच्चयः अपि दर्शितः उपादानकारणत्वं तस्य न सम्भवति कुतः चेतना अनधिष्ठितं तत् अतः इत्यर्थः इति कथं चेतना अनधिष्ठितम् इति न शौक्ल्यादिवत् तत् रूपं खलु रस तत् गुणः एव गुणस्य तु उपादानकारणत्वं तु न सम्भवति इति तदपि चकारेण दर्शितम् इति प्रवृत्त्यनुपपत्तेश्च इदं प्रधानम् इत्याकारकं कारणं न भवितुमर्हति कीदृशं प्रधानं सांख्योक्तं तन्त्रसिद्धं प्रधान अनधिष्ठितं प्राज्ञा अनधिष्ठितं प्रधानं कथमपि कारणं न भवितुमर्हति इत्यर्थः युक्त्यापि तत् समीचीनं न भवति इत्यर्थः न पयोऽम्बुवत् भवति खलु इति पुनः आक्षेपः पयः एवञ्च अम्बु पयः दधिभावं प्राप्नोति अम्बु जलं नारिकेलजलं तत् नारिकेलफलरूपेण परिणामं प्राप्नोति अन्तः एव तो तत्र तु कुत्रापि चेतनस्य अधिष्ठानं नास्ति खलु पयः आतञ्चनं कृतं दधि अभूत् किं तत्र चेतनस्य अधिष्ठानमस्ति कुत्रापि नास्ति नारिकेलजलं तदन्तः अपि कुत्रापि चेतनस्य अधिष्ठानं नास्ति फलरूपेण भवति अमृतफलं भवति पूर्णरूपेण तद्वत् अत्रापि इति किमर्थं न स्वीकर्तुं शक्यते यथा पयसा अम्बु जायते पयसा दधि भावः दधि जायते चेतना अनधिष्ठितं यथा अम्बुना नारिकेलजलेन नारिकेलफलं जायते चेतना अनधिष्ठितं तथा चेतना अनधिष्ठितमेव प्रधानं तस्मात् एतादृशं सत्त्वरजस्तमो भूयिष्ठं जगत् इत्याकारकं जायते इति किमर्थं न अङ्गीक्रियते इति चेत् तत्रापि चेतनस्य अधिष्ठानमस्ति अन्यथा न भवति यथा प्राज्ञा अनधिष्ठितस्यैव दधिभावेन नारिकेलचूतादिविचित्ररसरूपेण च परिणामः नारिकेलरूपेण चूतरूपेण भिन्नभिन्नरूपेण तस्य परिणामः दृश्यते तद्वत् प्रधानस्यापि केवलस्य जगदाकारेण परिणामः चेतना अनधिष्ठितस्यैव इति चेत् परिहरति तत्रापि तदपि पक्षीकृतं कथं यथा रथः तथा रथः यथा चेतना अनधिष्ठितं न चलति यथा चेतना अनधिष्ठितं भवनं न निर्मितं भवति तथा चेतना अनधिष्ठितं दधि निर्मितं न भवति चेतना अनधिष्ठितं नारिकेलफलं फलादिरूपेण चूतादिरूपेण च परिणतमपि न भवति तदपि पक्षीकृतं तदपि उपादाय एव तदुक्तम् इत्यर्थः तदपि तस्मिन्नेव पक्षे भवति कस्मिन् पक्षे रथादिपक्षे भवति इत्यर्थः यत्र रथादिषु अचेतनस्य प्राज्ञाधिष्ठितत्वं दृष्टं तद्व्यतिरिक्तं हि सर्वं पक्षीकृतं तत्सर्वमपि पक्षीकृत्यैव स्वीकृत्यैव एतदपि उक्तं तदपि अङ्गीकृत्य स्वीकृत्यैव उक्तं स्वीकृत्यैव उक्तमिति चेत् कोऽर्थः तदपि भगवदधिष्ठितमेव परिणतं भवति कार्याय कल्पते कुत्र कथमुच्यते तत् प्रमाणं श्रुतिः योऽप्सु तिष्ठन् यो अपः अन्तरं यमयति यम् आपः न वेद तदेव भवतः अपि अन्तर्यामी अमृतम् इति खलु उच्यते तत्रापि यो यः पृथिव्यां तिष्ठन् पृथिव्यान्तरः योऽप्सु तिष्ठन् अपाम् अन्तरः यः आकाशे तिष्ठन् आकाशोऽन्तरः इत्यादिवत् तदपि उपादाय एव उच्यते अतः अम्बुनि अपि अन्तर्यामी परमपुरुषः एव अम्बुनि एव अन्तर्यामी
परमपुरुषः चेत् अम्बुनः जलस्य विकाररूपेण विद्यमान रूपान्तररूपेण विद्यमान पयसि अपि अन्तर्यामिरूपेण स एव भवति। सः भवति अतः एव दधिभावेन भवति। सः दधिभावेन भवति चेदपि दधि तस्य अन्तर्यामिरूपेण सः वर्तते इति तु न जानाति। यथा मदन्तर्यामी सः परमपुरुषः इति अहं न जानामि, एवं परमपुरुषः एतस्य चक्षुषः उपनेत्रस्य अन्तर्यामी इति उपनेत्रं न जानाति, तथा सः न जानाति तथापि तदन्तर्यामी भूत्वा अस्य नियमनं तु तत् करोति परं ब्रह्म। यत् एतस्य परं ब्रह्म अन्तर्यामी परं ब्रह्म नियमनं करोति तदेव तवापि अन्तर्यामी भूत्वा तव नियमनं करोति। त्वं जानासि उत न जानासि तम् अन्तर्यामी रूपेण। जानाति चेदपि स एव करोति, न जानाति चेदपि तदेव करोति इत्यर्थः। एतावत्पर्यन्तं न ज्ञातवान् तथापि तदेव अन्तर्यामी रूपेण स्थित्वा तव नियमनम् अकरोत्। इतः पर्यन्तं तदन्तर्यामी परं ब्रह्म इति त्वया ज्ञातं, तथा इदानीमपि तदेव तव अन्तर्यामी रूपेण भूत्वा तदेव तव नियमनं करोति इति। तवापि तदेव अमृतशब्दवाच्यं परं ब्रह्म अन्तर्यामी इति तु स्पष्टरूपेण श्रुतौ उपपादितत्वात् तदपि उपादायैव, नाम अम्बु एतत् नारिकेलजलम् अम्बु पयः इत्यादिकमपि उपादायैव तदपि पक्षीकृत्यैव तदन्तर्यामी परं ब्रह्म इत्येवं रूपेणैव उक्तम् इत्यर्थः। यथा प्रधानस्य अधिष्ठानं परं ब्रह्म तथा अम्बु पयः इत्यादीनामपि परं ब्रह्मैव अधिष्ठानम् इत्यर्थः। इत्यादिश्रुतेः तदपि प्राज्ञा अधिष्ठितमेव, प्राज्ञेन तेन परं ब्रह्मणा चेतनेन महाचेतनेन अधिष्ठितमेव। व्यतिरेकानवस्थितेश्च अनपेक्षत्वात्। सर्गव्यतिरेकेण प्रतिसर्गावस्थयाः अनवस्थिति प्रसंगाच्च केवलं प्रधानं न कारणम् अन्यानपेक्षत्वात् प्रधानस्य सर्वदैव हि सृष्टिः प्रसज्यते। यदि केवलं प्रधानमेव कारणं तर्हि सर्वदा सृष्टिर्भवेत्। कुतः? कारणमस्ति चेत् कार्यं भवेत्। कारणमस्ति तथापि तेन कारणेन कार्यं न जायते यावत्पर्यन्तं चेतनाधिष्ठानं न भवति। सत्यं खलु? मृदा घटः न जायते यावता कुलालस्य प्रवृत्तिः तत्र न भवति। यदि चेतना अनधिष्ठितमेव जायते इति उच्यते तर्हि सर्वदा सृष्टिर्भवेत्। एवञ्च सर्गः प्रतिसर्गः इत्यादि नियमः अपि न भवेत्, है न? लयः अपि न भवेत्, नाशः अपि न भवेत्। कुतः? सृष्टिः सत्त्वरजस्तमोसां गुणः सृष्टं, पुनः नाशः कथं? न भवेत्। किमपि तत्तादृशं न भवेदेव। अतः व्यतिरेकः अपि, सृष्टिः तस्य व्यतिरेकः प्रतिसर्गः लयः प्रतिसर्गः पुनः उत्पत्तिः पुनः लयः इत्यादिकं तु किमपि न भवेत्, व्यवस्थितरीत्या न भवेत्। कदा? यदा चेतन अनधिष्ठितं तदा। चेतन अधिष्ठितं चेत् तत्सर्वं व्यवस्थितरीत्या भवति। यथा कुलाल अधिष्ठितं चेत् मृदा घटादिकं व्यवस्थितरीत्या, यदा कुलालः इच्छति घटं निर्मातुं तदानीं घटः एव निर्मितो भवति। यदा च कुलालः तस्मात् मृत्तिकायाः परस्तात् शरावं निर्मातुम् इच्छति तदानीं तदनुगुणत्वेन रूपेणैव प्रवृत्तिं करोति, व्यापारादिकं करोति। अतः तत्तादृशमेव जायते। यदि चेतना अनधिष्ठितं तर्हि उत्पत्तिः लयः
पुनरुत्पत्तिः पुनर्लयः इत्यादि व्यवस्थादिकमेव न भवेत्। न केवलं तावदेव कारणमस्ति कार्यो भवेत् इति सर्वदा सृष्टिरेव भवेत् इत्यर्थः। तथा स्पष्टयन्ति सर्गव्यतिरेकेण प्रतिसर्गावस्थया अनवस्थितिप्रसङ्गाच्च तत्रापि व्यवस्था न भवति अनवस्थितिः केवलं प्रधानम् अतः केवलं प्रधानं न कारणं युक्त्या अपि प्रधानकारणवादः कीदृशः प्रधानकारणवादः परं ब्रह्म अनधिष्ठितप्रधानकारणवादः तन्त्रसिद्धः न घटते न युज्यते अन्य अनपेक्षत्वात् अन्यस्य कस्यापि अपेक्षा नास्ति प्राज्ञस्य चेतनस्य अपेक्षा नास्ति अतः प्रधानमस्ति सत्त्वरजस्तमोमयम् अतः तस्मात् सृष्टिः भवेत् कुतः कारणं केवलं सत्त्वं रजः तमः एतदेव खलु एतस्य विषमावस्था इत्यपि भवतु नाम विषमावस्था अस्ति चेत् सृष्टिर्भवेत् एवं तु न भवति चेतनसम्बन्धः अपेक्षितः तदपि प्राज्ञाद प्रधानस्य सर्वदैव हि सृष्टिः प्रसज्यते अतः तदपि न भवितुमर्हति अन्यत्राभावाच्च न तृणादिवत् धेनुः अस्ति धेनुः तु चेतनः सः तृणं भुङ्क्ते भुक्तेन तृणेन पयः जायते परिणामो दृष्टः चेतनाधिष्ठितः एव भवतु नाम तृणं तु कारणम् उत्पत्तिः पयसः भवति पश्यतु तत्रापि दृश्यते अन्यत्र अभावाच्च धेन्वादिना उपयुक्तं हि तृणोदकादि स्वयमेव क्षीराकारेण परिणमते धेन्वादिना भुक्तं धेनुः महिषः अजा इत्यादिकं तृणं जलम् इत्यादिकं भुङ्क्ते तत्र अन्तः कोऽपि चेतनः तत्र किमपि कार्यादिकं न करोति परन्तु पयोरूपेण जनिः भवति परिणामो भवति तद्वत् प्रधानादपि एतादृशं चित्रविचित्ररूपेण विद्यमानं जगत् इत्याकारकं सत्त्वं रजः तमः इत्यादि गुणसम्बन्धेन जायते इति किमर्थं न अङ्गीकर्तुं शक्यते चेतनादिस्य अधिष्ठानं किमर्थम् अपेक्षितं नापेक्षितं खलु कोऽपि चेतनः तत्र अन्तः गत्वा उपविश्य क्षीरस्य निर्माणं करोति किं न करोति भुक्तम् आयाति धेन्वादिना उपयुक्तस्यापि तृणादेः क्षीराकारेण परिणामः प्राज्ञाधिष्ठितत्वादेव भवति इत्यभ्युपेतव्यम् कुतः अन्यत्राभावात् धेन्वादिना उपयुक्तं तृणादिकं परन्तु तत्रापि पयोरूपेण परिणामः चेतनाधिष्ठानादेव भवति अन्तः महाचेतनः कश्चन तदर्थं कार्यं करोति प्रेरयति व्यवस्थापयति अतः सृष्टं भवति तत्तादृशं क्षीरादिकम् अन्यथा तृणं जलम् इत्यादीनां भक्षणं यथा धेनुः करोति तथा अनडुः बलिवर्धः सोऽपि करोति किं तदीय परिणामे क्षीरं भवति वा न भवति अनडुहात् न भवति एतस्मादेव भवति अजा भुङ्क्ते चेदेव भवति पुमान् अजः भुङ्क्ते चेत् तस्मात् क्षीरं न भवति नोत्पद्यते अन्यत्र अभावात् तृणादिवत् इत्यपि न वक्तुं शक्यते तृणादिवत् धेन्वादिषु परिणामः यथा तथा जगतः उत्पत्तिः इत्यपि न वक्तुं शक्यते
अन्यत्र अभावात् अनडुहाद्युपयुक्तस्य प्रहीणस्य वा तृणादेः प्रकर्षेण हीनस्य स्वीकृत्य पूर्णरूपेण तत् यथा धेनुः भुङ्क्ते तदपेक्षयापि अधिकादधिकरूपेण सम्यक् रूपेण पचनादिकं कृत्वा सम्यक् कृत्वा भुङ्क्ते अनडुः बलिवर्धः सम्यक् भुङ्क्ते चेदपि तस्मात् गोमयमेव सृष्टं भवति न हि कदापि क्षीरादिकम् अतः तस्मात् न भवति धेन्वादिना भुक्तेन न भवति अतः धेन्वादिभुक्तस्य क्षीररूपेण परिणामार्थं कस्यचित् महाचेतनविशेषस्य प्रवृत्तिः अस्ति अन्यथा तन्न भवति अत एव यत्र अस्माकं कारणत्वं स्पष्टरूपेण न ज्ञायते तत्र तु सर्वथा अन्यस्य कस्यचित् महाचेतनस्य परमपुरुषस्य आधारत्वं तु अस्माभिः अङ्गीकर्तव्यमेव यत्र न भवति तत्रैव इति किं सर्वत्रापि तस्यैव कारणत्वम् अहं करोमि चेदपि मदन्तर्यामी भूत्वा स एव करोति यथा धेन्वन्तर्यामी भूत्वा भुक्ततृणादिना पयः क्षीरादिकम् उत्पादयति तथा अतः सर्वत्रैव परमपुरुषस्य कारणत्वं तस्यैव केवलं कारणत्वं निमित्तकारणत्वमपि न उपादानकारणत्वमेव सर्वत्र परमपुरुषस्य निमित्तत्वं तु अस्त्येव अतः सर्वतंत्र प्रतितंत्र सिद्धान्तरूपेण परमपुरुषस्य अभिन्ननिमित्तोपादानकारणत्वं श्रुतिः अस्मत्कृते दर्शयति इति सिद्धान्ते अङ्गीक्रियते अनडुहाद्युपयुक्तस्य प्रहीणस्य वा तृणादेः क्षीरारकारेण परिणाम अभावात् तृणादिवत् अत्र चेतन अनधिष्ठितस्यैव जगता जगद्रूपेण परिणामः इत्यपि वक्तुं न शक्यते पुरुषाश्मवदिज्येत् तथापि प्राज्ञानधिष्ठितमपि प्रधानं चैतन्यमात्रवपुः निष्क्रियः पुरुषः सन्निधिमात्रेण सर्गादौ प्रवर्तयति वयमपि पुरुषम् अङ्गीकुर्मः परन्तु पुरुषः केवलं तत्र भवति पुरुषस्तु पुष्करपलाशवन्निर्लेपः इति खलु वदन्ति ते पुरुषः तस्य समीपे भवति चेत् तत्कार्यमेव भवति सः निर्लिप्तः तदीयप्रवृत्तिः नापेक्षिता पुरुषः अश्मवत् पाषाणवत् सन्निधिमात्रेणैव तस्य स्थितिर्भवति चेत् तद्भवति इत्यङ्गीकुर्मः तत्रापि अश्म यद्वर्तते तत्रापि पुरुषः यो वर्तते तत्रापि तदन्तर्यामिरूपेण परमपुरुषः भूत्वा एव तस्मात् सृष्टिर्भवति अश्मवत् तद्भवति इत्यपि न अश्म यद्वर्तते तस्मात् किमपि मूर्त्यादिकं सृष्टं भवति चेदपि चेतनाधिष्ठानं तत्र अपेक्षितमेव अश्म एवमेव पतितं तद्विषये परमपुरुषबुद्धिः भवति अथवा अन्यत् किमपि बुद्धिर्भवति तदपि तदन्तर्यामिरूपेण तस्य विद्यमानत्वादेव भवति अन्ते अन्यथा न भवति चेतन अनधिष्ठितं किमपि जगति इतरे वस्तु एव नास्ति भगवदन्तर्यामित्वरहितं किमपि वस्तु नास्ति वस्तुनः वस्तुत्वमेव भगवत्प्रवेशेन भवति
अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरणवाणी एतस्य नामव्याकरणं रूपव्याकरणमपि परमपुरुषस्य प्रवेशादेव सिद्ध्यति तदन्तर्यामित्वादेव सिद्ध्यति इति खलु सिद्धान्तः। अतः पुरुषाश्मवत् इति उच्यते चेत् तदपि न भवति। तत्रापि परमपुरुष अन्तर्यामित्वमेव प्राज्ञा अनधिष्ठितत्वं नास्त्येव। अतः वदति चैतन्यमात्रवपुः निष्क्रियः पुरुषः स्वसन्निधिमात्रेण सर्गादौ प्रवर्तयति। यथा कथमिति चेत् तत्कृते दृष्टान्तं वदति। दृक्शक्तियुक्तः इति चेत् दर्शनं कर्तुं योग्यः परन्तु पङ्गुः, गन्तुं न शक्तः, पादः नास्ति, करचरणादिविहीनः, दृक्शक्तियुक्तः। एवम् अपरः सः अन्धः परन्तु पङ्गुः न, करचरणादिकं सम्यक् वर्तते। तदानीं किं भवति? अन्धः पङ्गोः सहायेन गच्छति, पङ्गुः अन्धस्य सहायेन गच्छति, कार्यं करोति। अन्धः पङ्गोः साहाय्येन गच्छति, पङ्गुः अन्धस्य सहाय्येन पश्यति, नाम विवरणं करोति, तदाधारेण सः कल्पनां करोति, कार्यं करोति। गन्तुं न समर्थः सः, गमनं एतस्मात् कारयति, दर्शनं सः स्वयं करोति, सः द्रष्टुं न शक्तः। एवं पङ्गुन्धन्यायवत् पुरुषः तत्र प्रधानस्य समीपे भवति चेत् अलं तस्मात् सृष्टिर्भवति, पङ्गुन्धन्यायवत्। एतस्मात् एतस्य उपस्थितिर्न भवति चेत् न भवति, एतस्य उपस्थितिर्भवति चेत् तस्मात् भवति। अतः चेतनः केवलं तत्र तु अश्मवत् स्थितिमात्रम् इति उच्यते चेदपि न। चेतनस्य तु तत्र अधिष्ठानमेव अपेक्षितं। किं चेतनेऽपि अधिष्ठानम् अपेक्षितम् इत्येव सिद्धान्तः। केवलं प्राज्ञाधिष्ठितम् अचेतनं प्रधानं कार्यं जनयति इति न, महाचेतनरूप परमपुरुषाधिष्ठितः पुरुषः एव कार्यकरणेऽपि समर्थो भवति। नाम तदपि कारणं भवति, अन्यथा तस्यापि कारणत्वं नास्ति। गमन यथा दृक्शक्तियुक्तः गमनशक्तिविकलः पङ्गुः पुरुषः, अन्धं दृक्शक्तिविकलं प्रवृत्तिशक्तियुक्तं पुरुषम्, अन्धः कः? सः प्रवृत्तिशक्तियुक्तः परन्तु दृक्शक्तिविकलः पुरुषं स्वसन्निधानात् प्रवर्तते। सः स्वयं तत्र पार्श्वे वर्तते चेत् तं प्रवर्तयति। कुतः? मार्गदर्शनं एषः करोति। तद्वत् एषः पार्श्वे अस्ति चेदलं सृष्टिर्भवति। कस्मात्? प्रधानात्। इत्येवं रूपेण उच्यते। यथा च अयस्कान्त अश्मा स्वसन्निधानात् अयः प्रवर्तयति। अयस्कान्तः भवति चेत् अयः तत्र पतितं भवति परन्तु तस्य प्रवृत्तिर्न भवति। यदा अयस्कान्तं समीपं गच्छति तदानीं तस्य प्रवृत्तिर्भवति, एतत् समीपम् आगच्छति। एवं एतस्य सामीप्यमस्ति चेत् अलं प्रधानात् सृष्टिर्भवति। इति किमर्थं न स्यात् इति चेत् तत्रापि तथापि तदपि भगवदन्तर्यामिकमेव कार्यं करोति। पुरुषमहाचेतनस्य परमपुरुषस्य अन्तर्यामित्वमस्ति। अतः अयः अयस्कान्तम् अयः आकर्षति, प्रवर्तयति। एवं भगवदन्तर्यामित्वस्य तत्र विद्यमानत्वादेव हेतोः चेतन अधिष्ठानस्य प्राज्ञाधिष्ठानस्य एतस्मिन् विद्यमानत्वादेव हेतोः एषः पङ्गुः
अंधं प्रवर्तयति अन्यथा अंधः कथं प्रवृत्तो भवति भगवदन्तर्यामित्वम् अस्ति चेदेव तद्भवति इत्यर्थः प्राज्ञाधिष्ठितमेव इत्यर्थः परिहरति तथापि तद्वदपि प्रधानस्य प्रवृत्तिः न उपपद्यते तदानीमपि तथापि प्रधानस्य प्रवृत्तिर्नास्ति केवलस्य प्रधानस्य प्रवृत्तिः तथापि नास्ति तत्र हि पंगोः पुरुषस्य गमनशक्तिविकलस्यापि पंगुः गमनशक्तिविकलः परन्तु मार्गदर्शनं करोति सत्यं खलु मार्गोपदेशादिव्यापारः दृश्यते अंधस्य चाक्षुषव्यापारविरहेऽपि चाक्षुषव्यापारः नास्ति दर्शनं न भवति तथापि पंगूपदेशग्रहणादिः पंगोः उपदेशस्य ग्रहणं कर्तव्यं खलु तत्तादृशः चेतनधर्मः एतस्मिन् अस्ति अतः प्रवृत्तो भवति केवलं सः वदति चेत् प्रवृत्तो न भवति तदीय उपदेशस्वीकाररूपः एकः चेतनधर्मः वर्तते अतः प्रवृत्तो भवति अंधो न पंगुः परन्तु ब्रैन् कार्यं न करोति सः पंगुः कियान् वा उपदेशं करोतु एषः प्रवृत्त एव न भवति अतः चेतनधर्मं विना कथमपि न भवितुमर्हति भवतीव भाति मोहात् एतादीया उक्तिः प्रायः अस्मत्कृते ओहो एवमेव इति ज्ञायते परन्तु वस्तुतः तत् तादृशं नास्ति दृक्शक्ति पुरुषः पंगुः पश्यन्तु अंधस्य चाक्षुषव्यापारविरहेऽपि पंगूपदेशग्रहणादिः चेतनधर्मः अस्ति अयस्कान्तमणेरपि अयः प्रवृत्तौ कादाचित्कम् अयः सन्निधानं विद्यते अयसः प्रवृत्तौ अपि अयः सन्निधानं सान्निध्यमपेक्षितं दूरे अस्ति चेत् प्रवृत्तिं करोतु नाम प्रवृत्तिर्न भवति सान्निध्यम् अपेक्षितं तदानीमेव भवति अन्यथा तु न भवति इह तु सन्निधिमात्रातिरेकी तादृशः कश्चित् उभयत्रापि न विद्यते पुरुषसन्निधानस्य नित्यत्वेन नित्यसर्गप्रसक्तिः अस्तु सन्निधिमात्रातिरेकी तादृशः कश्चित् पुरुषः इति चेत् सन्निधिमात्रं सान्निध्यं मात्रं वर्तते पुरुषस्य अतः तस्मादेव सृष्टिः इत्येवं रूपेण भवति चेत् सर्वदा सृष्टिर्भवेत् पुरुषः सर्वदा वर्तते एव पुरुषस्य सन्निधानात् सृष्टिः पुरुषस्य सन्निधानात् सर्वदा सृष्टिर्भवेत् सर्गः इत्याकारकः अपि न भवेत् लयः अपि न भवेत् प्रतिसर्गः अपि न भवेत् अतः पुरुषसन्निधानस्य नित्यत्वेन नित्यसर्गप्रसक्तिः अपि तथा सति प्रतिसर्गाभावः अपवर्गाभाव प्रतिसर्गः अपि नास्ति अपवर्गः अपि नास्ति मोक्षः अपि न भवति सर्वदा सृष्टिश्चेत् कदा तत्कृते मोक्षस्य प्रसक्तिः अपि न भवति इति स्यात् अंगित्वानुपपत्तेश्च अंगित्वं गुणानाम् उत्कर्ष अपकर्ष रूप अंगांगी भावेन जगत् प्रवृत्तिः प्रतिसर्गावस्थायां साम्यावस्थानाम् एकस्य उत्कर्ष रूप अंगित्वानुपपत्तेश्च न संभवति गुणः सः यद् सत्वं रजः तमः गुणः तस्य उत्कर्ष अपकर्ष रूप अंगांगी भावः जगत् प्रवृत्तौ कारणं यस्य उत्कर्षो भवति तत्तादृशः पदार्थः सृष्टो भवति इति खलु उच्यते तदानीं पश्यतु प्रतिसर्गावस्थायां प्रत्येकस्मिन्नपि सर्गे सर्गावस्थायां लयावस्थायां तत् साम्यरूपेण भवति साम्यावस्थरूपेण भवति तस्य एकस्य उत्कर्षः भवेत् खलु तदुत्कर्षे कस्यापि हेतुत्वम् अपेक्षितं खलु चेतन अनधिष्ठितं कथम् उत्कृष्टं भवति तत् उत्कर्षभावं प्राप्नोति अतः उत्कर्षरूप अंगित्वं यत् वर्तते तदपि नोपपद्यते तत्र चेतनसम्बन्धः नास्ति चेत् एकस्य गुणस्य उत्कर्षभावः अपि न भवति उत्कर्षभावः भवति चेदेव तादृशस्य सात्विकस्य राजसस्य तामसस्य वा सृष्टिर्भवेत् अतः
तत्र अङ्गिरूपेण उत्कर्षः अपेक्षितं खलु तदपि वदन्ति उत्कर्षरूप अङ्गित्व अनुपपत्तेश्च सृष्टिः न सम्भवति तत्रापि उत्कर्षः अस्ति इति चेत् न सर्वदा तत्र उत्कर्षः अस्ति इति वदन्ति चेत् सर्वदा सृष्टिर्भवेत् तदानीं सर्वदा तु सृष्टिर्न भवति सर्वदा सर्वस्य सृष्टिर्भवेत् एकैकस्यापि उत्कर्षः एव तदानीमेव सृष्टिः इत्यपि न भवेत् इत्यर्थः अतः सृष्टिलयव्यवस्थायामपि सर्वथा अव्यवस्था इत्येवं रूपेण स्यात् इत्यर्थः अन्यथानुमितौ च ज्ञशक्तिवियोगात् उक्तप्रकारात् व्यतिरेकव्यतिरिक्तप्रकारेण प्रधानानुमितौ च प्रधानस्य ज्ञातृत्वशक्तिवियोगात् रचनानुपपत्त्यादयो दोषाः तदवस्थाः अन्यथानुमितौ च ज्ञशक्तिवियोगात् व्यतिरिक्तप्रकारेण प्रधानानुमितौ प्रधानादेव एतत् जगत् सृष्टं भवति इत्येवं रूपेण व्यतिरिक्तप्रकारेण चेतन अनधिष्ठितस्यैव इत्येवं रूपेण अङ्गीक्रियते चेत् प्रधानस्य ज्ञातृत्वशक्तिवियोगः पश्यन्तु प्रधाने ज्ञातृत्वं तु नास्ति एव ज्ञातृत्वशक्तिः नास्ति तस्मिन् ज्ञानमेव नास्ति इति चेत् तस्मात् सृष्टिः अपि न भवति इत्यर्थः इति ज्ञशक्तिवियोगात् ज्ञातृत्वशक्तिवियोगात् रचना नाम जगद्रचना अपि नोपपद्यते तत्तादृशाः दोषाः तदवस्थाः एव भवन्ति इत्यर्थः अभ्युपगमे अप्यर्थाभावात् प्रधान अनुमानाभ्युपगमेऽपि प्रधानेन प्रयोजनाभावात् प्रधानं कारणम् इति अनुमानेन युक्त्या अंगीकृतम् अभ्युपगमेऽपि प्रधानेन प्रयोजनाभावात् प्रधानेन किमपि प्रयोजनमेव नास्ति अभ्युपगमेऽपि प्रधानं कारणम् इत्यङ्गीक्रियते चेदपि तस्मात् किमपि प्रयोजनमेव नास्ति यत् प्रयोजनाभावात् न तदनुमेयम् तत् अनुमेयं न भवति पुरुषस्य भोगापवर्गार्थतया हि प्रधानप्रवृत्तेः सप्रयोजनत्वम् पुरुषस्य कृते भोगः पुरुषस्य कृते मोक्षः इति भवति चेदेव खलु प्रधानेन सृष्टिः भवति चेत् तत्कृते किमपि प्रयोजनं पुरुषः पुष्करपलाशवन् निर्लिप्तः सः एवमेव भवति तस्य कृते उत्पत्तिः सृष्टिः अपि नास्ति लयः अपि नास्ति नाम मोक्षः अपि नास्ति प्रयोजनमेव नास्ति तर्हि प्रयोजनमेव नास्ति चेत् प्रधानस्य कारणत्वम् अङ्गीकृत्य किं कुर्मः अतः एतस्य चेतनस्यैव कारणत्वम् अस्माभिः कथमपि उपपादनीयम् इत्यर्थः भोगापवर्गतार्थतयाभिः प्रधानप्रवृत्तेः सप्रयोजनत्वात् चैतन्यमात्रपुरुषो वपुषो निष्क्रियस्य नित्यनिर्विकारस्य पुरुषस्य इतरेतराध्यासकृत प्रकृतिदर्शनरूपभोगः तद्विवेचनरूप अपवर्गश्च न सम्भवति पुरुषः नित्यनिर्विकारः पुरुषस्तु पुष्करपलाशवन्निर्लिप्तः यदि चेत् तत्कृते किमपि प्रयोजनं नास्ति सः मुक्तोऽपि न भवति सः पुनः बन्धितोऽपि न भवति तत्कृते अनुभवः अपि नास्ति तर्हि किमर्थम् इतरेतर अध्यासकृत प्रकृतिदर्शनरूपभोगः प्रकृतिदर्शनं प्रकृतिं पश्यति प्रकृतिम् अनुभुङ्क्ते तत्कृतः भोगः अपि विवेचनं तदीयः अपवर्गः तस्मात् मोक्षः इत्यादयः अपि न सम्भवन्ति यदि प्रधानस्य कारणत्वम् अङ्गीक्रियते तदानीं तु एतत् किमपि न सम्भवति अतः चेतनाधिष्ठितस्यैव प्रधानस्य कारणत्वं वक्तव्यम् चेतना अनधिष्ठितस्य प्रधानस्य कारणत्वम् उच्यते चेत् तादृश दोषादिकमपि तत्र सम्भवति निर्विकारस्य
प्रकृतिसन्निधानेन सम्भवति इति चेत् न निर्विकारः सः यद्यपि पुरुषः तथापि प्रकृतिसान्निध्यं भवति चेत् तत्र विकारः जायते अतः सम्भवति इति चेत् उभयोः नित्यत्वेन पुरुषः अपि नित्यः एषः अपि नित्यः प्रकृतिः अपि नित्या अतः सर्वगतत्वेन च सन्निधानस्य नित्यत्वात् पुरुषः अपि अस्ति प्रधानमपि अस्ति सर्वदा वर्तते अतः कदापि अपवर्गः एव न भवेत् सृष्टिरेव भवेत् सर्वदा इत्यर्थः तथाविधसन्निधेरेव अपवर्गहेतुत्वे भोगासिद्धिश्च अपवर्गहेतौ अपि तदा तादृशसन्निधिः एव अपेक्षिता मोक्षप्राप्तावपि पुरुषस्य सान्निध्यमपेक्षितम् इति चेत् तदानीं तत्कृते भोगः न भवति अपवर्गः एव भवेत् सर्वदा भोगः न भवेत् प्रपञ्चे इति पुनः भोगासिद्धिश्च तदानीम् अचेतन अनधिष्ठितस्य प्रकृतेः कारणत्वम् अङ्गीक्रियते चेत् एतादृशी स्थितिर्भवति विप्रतिषेधाच्च असमञ्जसं विप्रतिषिद्धञ्च इदं सांख्यदर्शनम् प्रकृतेः परार्थतया पुरुषो द्रष्टा भोक्ता अधिष्ठिता इत्याहुः इदं विशेषेण प्रतिषिद्धं सांख्यदर्शनम् पूर्णरूपेण निषिद्धं सांख्यदर्शनं दूरीकृतं सांख्यदर्शनम् कुतः प्रकृतेः परार्थतया पुरुषः द्रष्टा भोक्ता अधिष्ठाता इत्याहुः कः द्रष्टा पुरुषः भोक्ता सः एव अधिष्ठातापि स एव प्रकृतेः परार्थतया प्रकृतेश्च पुरुषस्य भोगापवर्गतया प्रयोजनत्वं सप्रयोजनत्वञ्च प्रकृतिः अपि सप्रयोजना कदा भवति इति चेत् पुरुषस्य भोगाय पुरुषस्य अपवर्गाय भवति अतः प्रकृतिः सप्रयोजनम् इत्येवं रूपेण उच्यते तदानीं प्रकृत्यैव साधनभूतया पुरुषः भोगम् अपवर्गञ्च अश्नुते इति च उक्तेः प्रकृत्यैव साधनभूतया प्रकृतिरेव साधनं प्रकृतेः सम्बन्धेनैव पुरुषः भोगं प्राप्नोति प्रकृतेः वियोगेनैव पुरुषः मोक्षं प्राप्नोति इति वक्तव्यं भवति अश्नुते इति च उक्तेः स च पुरुषः कः सः चैतन्यमात्रवपुः तस्य कृते तु चैतन्यमेव शरीरं चैतन्यमात्रवपुः चैतन्यम् इति पुरुषः इति अन्यः इति नास्ति चैतन्यमात्रवपुः सः नित्यनिर्विकारः न द्रष्टा न भोक्ता न कर्ता इत्येवं रूपेण उच्यते कैः तान्त्रिकैः सांख्यैः अतएव पुरुषो न बध्यते न मोक्षसाधनम् अनुतिष्ठति न च मुच्यते इति वदन्ति पुरुषस्तु न मुच्यते न बध्यते इति खलु वदन्ति ते अतः सः नित्यः निर्विकारः पुरुषः प्रकृतिः अचेतनभूतैव पुरुषसन्निधानात् पुरुषधर्मं चैतन्यं स्वस्मिन् स्वधर्मं कर्तृत्वं पुरुषे च अनुसन्धाय बध्यते मोक्षसाधनम् अनुतिष्ठति मुच्यते इति च आहुः के तान्त्रिकाः किमिति प्रकृतिः अचेतनभूतैव पुरुषसन्निधानात् प्रकृतिः अचेतनभूता एव पुरुषस्य सान्निध्यात् पुरुषस्य धर्मः यो वर्तते चैतन्यं तत् अवाप्नोति तत् स्वस्मिन् आरोपयति इत्यर्थः यद् पुरुषधर्मं चैतन्यं स्वस्मिन् स्वधर्मं कर्तृत्वं पुरुषे आरोपयति वस्तुतः पुरुषे कर्तृत्वं नास्ति प्रधाने एव कर्तृत्वं वर्तते यतोहि एषः न कर्ता पुरुषः कर्तापि सा एव प्रकृतिः कर्त्री इति खलु उच्यते अतः कर्तृत्वं पुरुषे आरोपितं भवति अनुसन्धानं करोति एषः प्रकृतिसम्बन्धेन अतः बन्धितो भवति अहङ्कर्ता इत्येवं रूपेण बध्यते यदा च मोक्षसाधनम् अनुतिष्ठति तदानीं मुक्तः भवति एषः नाम प्रकृतेः
परस्तात् मुक्तो भवति इति च ते आहुः। तदानीम् अध्यासरूपम् अनुसन्धानं हि चेतनधर्मः तथा प्रकृतिः अनुपकारिणः पुरुषस्य भोगापवर्गस्वरूपं प्रयोजनं साधयति इति उपकारिणी इति च आहुः। पश्यन्तु, चेतनः एषः पुरुषः, पुरुषे अनुसन्धानं भवति। किं? प्रकृतिरूपेण अध्यासः भवति तस्य कृते, नाम प्रकृतिसम्बन्धेन एतस्मिन् कर्तृत्वम् इत्यादिकम् आरोपितम् अभूत्, एतस्मिन् नास्ति। अनुसन्धानं करोति एषः चेतनः, यानी अनुसन्धानं हि चेतनधर्मः। प्रकृतिः अनुपकारिणः पुरुषस्य, एषः पुरुषः पुष्करपलाशवन् निर्लिप्तः, भोगः एवञ्च अपवर्गम् उभयमपि एतस्य कृते प्रयोजनं साधयेतः। एषः चेतनः पुरुषः प्रयोजनरूपेण अवाप्नोति प्रकृतिसम्बन्धेनैव। तदानीम् एतस्य पुरुषस्य कृते प्रकृतिः उपकारिणी भवति इति ते सांख्यतन्त्रसिद्धाः ते उपपादयन्ति इति च आहुः। तदानीं किमभूत्? अध्यासरूपबन्धादयः पुरुषस्य न सन्ति। अध्यासरूपपुरुषादयः बन्धादयः कस्य भवन्ति? बन्धः अपि प्रकृतिसम्बन्धेन एतस्य कृते भवति, एतस्मिन् नास्ति इत्यर्थः। एषः चेतनः बन्धितो न भवति, प्रकृतेः सम्बन्धेन एषः बन्धितो भवति। नाम बन्धः अपि चेतनधर्मः न अचेतनधर्मः भवति, नाम प्रकृतेः धर्मः भवति। यतोहि प्रकृतिसान्निध्यात् खलु एषः बन्धितो भवति, अन्यथा तु बन्धः एव नास्ति। यतोहि पुष्करपलाशवन् निर्लिप्तः अश्मवत् पाषाणवत् एषः। अतः पुरुषस्य न सन्ति इति चेत् कस्तस्य उपकारः? पुरुषस्य कृते एतादृशं किमपि नास्ति इति चेत् पुरुषस्य कृते प्रकृतेः सम्बन्धेन कोऽयम् उपकारः? उपकारः एव नास्ति, अपि तु अपकारः अस्ति। एतस्य कृते किमपि प्रयोजनं नास्ति, प्रयोजनमिव भाति। एतस्य कृते प्रकृतिसम्बन्धेन किमपि प्रयोजनमेव न। एषः बन्धितः एव भवति, मुक्त एव न भवति, मुक्तो भवतीव भाति, परन्तु मुक्तिर्न भवति। एवमेव एतेषां सिद्धान्तानुगुणत्वेन रूपेण आलोकयामः चेत् ज्ञायते। अतः प्राज्ञ अनधिष्ठितप्रकृतिः जगत्कारणं भवति इति तु वयं कथमपि अङ्गीकर्तुं न शक्नुमः। युक्त्या च तत् अनुपपत्तेः। एवम् अन्योन्यविरुद्धभाषणात् परस्परम् एतत् सर्वमपि भाषणं विरुद्धमेव भाषणं भवति, तेन किमपि साधितं न भवति, परस्पर अनुकूलं नास्ति, विरोधस्यैव सत्त्वात् एतादृशेन भाषणेन कार्यं न भवति इति कृत्वा कथमपि वयं भगवदनन्तर्यामिकं भगवदनधिष्ठितं प्रधानम् एके नोट्कोण्डु भगवदनधिष्ठितं प्रधानं जगत्कारणमिति तु नाङ्गीकुर्मः इत्यर्थः। श्रीमते रामानुजाय नमः इति रचनानुपपत्त्यधिकरणम्।